श्री आदित्य हृदय स्तोत्रम ततो युद्ध परिश्रांतं समरे चिंतया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य राम मगस्त्यो भगवास्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेस तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डको सुमान् हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुःषामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः सूर्याय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय शारङ्गाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्ते स वैभूतं तमेव सृजति प्रभुः पायत्ते स तपत्ते स वर्षत्ते स गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसेदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा
धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधेऽभवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसङ्क्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। श्रीवाल्मीकीये रामायणे युद्धकाण्डे अगस्त्यप्रोक्तम् आदित्यहृदयस्तोत्रं सम्पूर्णम्। व्यासप्रोक्तं सूर्यहृदयस्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैरिग्यजुषामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्धनातेनैव मन्त्रतः ॐ खन्द्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यमुमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां पराङ्गतिं विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय दुजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विह्निं विधिवज्जुहुयाज्जातवेदसम् ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः व्यासप्रोक्तं सूर्यहृदयस्तोत्रं सम्पूर्णम् याज्ञवल्क्यकृतं सूर्यस्तोत्रं याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे
ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः। नमोऽग्निसोमभूताय जगतः कारणात्मने। भास्कराय परं तेजस्सौषुम्नरुचिबिभ्रते। कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे। ध्येयाय विष्णुरूपाय परमाक्षररूपिणे। बिभर्ति यस्सुरगणानाप्यायेन्दुं स्वरश्मिभिः। स्वधामृतेन च पितृंस्तस्मै तृप्तात्मने नमः। हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः। तस्मै त्रिकालरूपाय नमः सूर्याय वेधसे। अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः। तस्य धामधरो देवो नमस्तस्मै विवस्वते। सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणम्। यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते। स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते। पवित्रकारणात्माय तस्मै शुद्धात्मने नमः। नमः सवित्रे सूर्याय भास्कराय विवस्वते। आदित्यायादिभूताय देवादीनां नमो नमः। हिरण्मयं रथं यस्य केतवो मृतवाजिनः। वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। विष्णुपुराणे तृतीयभागे पञ्चमाध्यायनितर्गतं याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्। श्री आदित्यहृदयस्तोत्रम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम्। उपगम्याब्रवीद् राम मगस्त्यो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं। येन सर्वा नरीन् वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं। जयावहं जपं नित्यमक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं। पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः। पितरो वसवः साध्या अस्मिनौ मरुतो मनुः। वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोसुमान्। हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः। अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुःषामपारगः। घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रहतारणा मधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः सूर्याय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः।
जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय शारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते। ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्ते स वैभूतं तमेव सृजति प्रभुः। पायत्ते स तपत्ते स वर्षत्ते स गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् नावसेदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा ततोऽगस्त्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत्। सर्वयत्नेन महता वृतस्तस्य वधे भवत्। अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः। निशिचरपतिसङ्ख्यं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। श्रीवाल्मीकीये रामायणे युद्धकाण्डे अगस्त्यप्रोक्तम् आदित्यहृदयस्तोत्रं सम्पूर्णम्। व्यासप्रोक्तं सूर्यहृदयस्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यमुदयन्तं समाहितः। मन्त्रैस्तु विविधैः सौरैरिग्यजुषामसम्भवैः। उपस्थाय महायोगं देवदेवं दिवाकरं। कुरवीतप्रणतिं भूमौ मूर्धनातेनैव मन्त्रतः। ॐ खन्द्योताय च शान्ताय कारणत्रयहेतवे। निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम्। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः। पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनम्। त्वमेव विश्वं बहुधा जातयज्जायते च यत्। नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अम्बिकापतये तुभ्यमुमायाः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः।
प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरम् हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां पराङ्गतिम् विश्वं पशुपतिं भीमं नरनारीशरीरिणम् नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमम् प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय दुजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवम् ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विह्निं विधिवज्जुहुयाज्जातवेदसम् ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः व्यासप्रोक्तं सूर्यहृदयस्तोत्रं सम्पूर्णम् याज्ञवल्क्यकृतं सूर्यस्तोत्रम् याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः नमोऽग्निसोमभूताय जगतः कारणात्मने भास्कराय परं तेजस्सौषुम्नरुचिबिभ्रते कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे ध्येयाय विष्णुरूपाय परमाक्षररूपिणे बिभर्ति यस्सुरगणा नाप्यायेन्दुं स्वरश्मिभिः स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः तस्मै त्रिकालरूपाय नमः सूर्याय वेधसे अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणम् यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते पवित्रकारणात्माय तस्मै शुद्धात्मने नमः नमः सवित्रे सूर्याय भास्कराय विवस्वते आदित्यायादिभूताय देवादीनां नमो नमः हिरण्मयं रथं यस्य केतवोऽमृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम् वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। विष्णुपुराणे तृतीयभागे पञ्चमाध्यायनितर्गतं याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्। श्री आदित्यहृदयस्तोत्रं ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम मगस्त्यो भगवांस्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं
चिन्ताशोकप्रशमन मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेस तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अस्मिनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डको सुमान् हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुःषामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः सूर्याय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय शारङ्गाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्ते स वैभूतं तमेव सृजति प्रभुः पायत्ते स तपत्ते स वर्षत्ते स गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसेदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधेऽभवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसङ्क्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्रीवाल्मीकीये रामायणे युद्धकाण्डे अगस्त्यप्रोक्तं
आदित्यहृदयस्तोत्रं सम्पूर्णम्। व्यासप्रोक्तं सूर्यहृदयस्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैरिग्यजुषामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्धना तेनैव मन्त्रतः। ॐ खन्द्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः। पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं। त्वमेव विश्वं बहुधा जातयज्जायते च यत्। नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अम्बिकापतये तुभ्यमुमायाः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां पराङ्गतिं। विश्वं पशुपतिं भीमं नरनारीशरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमम्। प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय दुजातये। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवं। ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य विह्निं विधिवज्जुहुयाज्जातवेदसम्। ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। व्यासप्रोक्तं सूर्यहृदयस्तोत्रं सम्पूर्णम्। याज्ञवल्क्यकृतं सूर्यस्तोत्रम्। याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे। ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः। नमोऽग्निसोमभूताय जगतः कारणात्मने। भास्कराय परं तेजःसौषुम्नरुचिबिभ्रते। कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे। ध्येयाय विष्णुरूपाय परमाक्षररूपिणे। बिभर्ति यः सुरगणानाप्यायेन्दुं स्वरश्मिभिः। स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः। हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः। तस्मै त्रिकालरूपाय नमः सूर्याय वेधसे।
अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणम् यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते पवित्रकारणात्माय तस्मै शुद्धात्मने नमः नमः सवित्रे सूर्याय भास्कराय विवस्वते आदित्यायादिभूताय देवादीनां नमो नमः हिरण्मयं रथं यस्य केतवो मृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम् वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। विष्णुपुराणे तृतीयभागे पञ्चमाध्यायनितर्गतं याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्। श्री आदित्य हृदय स्तोत्रम् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद् राम मगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेस तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अस्मिनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डको सुमान् हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदितेह पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुषामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः सूर्याय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय शारङ्गाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे
नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्ते स वैभूतं तमेव सृजति प्रभुः पायत्ते स तपत्ते स वर्षत्ते स गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसेदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगामस यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधेऽभवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसङ्ख्यं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। श्रीवाल्मीकीये रामायणे युद्धकाण्डे अगस्त्यप्रोक्तम् आदित्यहृदयस्तोत्रं सम्पूर्णम्। व्यासप्रोक्तं सूर्यहृदयस्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैरिग्यजुषामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्धनातेनैव मन्त्रतः ॐ खन्द्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यमुमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां पराङ्गतिं विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमम् प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय दुजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं
सर्वपापप्रशमनं वेदसारसमुद्भवम् ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विह्निं विधिवज्जुहुयाज्जातवेदसम् ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। व्यासप्रोक्तं सूर्यहृदयस्तोत्रं सम्पूर्णम्। याज्ञवल्क्यकृतं सूर्यस्तोत्रं। याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः। नमोऽग्निसोमभूताय जगतः कारणात्मने भास्कराय परं तेजस्सौषुम्नरुचिबिभ्रते कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे ध्येयाय विष्णुरूपाय परमाक्षररूपिणे बिभर्ति यस्सुरगणानाप्यायेन्दुं स्वरश्मिभिः स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः। हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः तस्मै त्रिकालरूपाय नमः। सूर्याय वेधसे अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते। सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणं यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते। स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते पवित्रकारणात्माय तस्मै शुद्धात्मने नमः। नमः सवित्रे सूर्याय भास्कराय विवस्वते आदित्यायादिभूताय देवादीनां नमो नमः। हिरण्मयं रथं यस्य केतवो मृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। विष्णुपुराणे तृतीयभागे पञ्चमाध्यायनितर्गतं याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्। श्री आदित्यहृदयस्तोत्रं। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद् राम मगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेस तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः
खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डको सुमान् हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदितेह पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभेदी ऋग्यजुःषामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः सूर्याय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय शारङ्गाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्ते स वैभूतं तमेव सृजति प्रभुः पायत्ते स तपत्ते स वर्षत्ते स गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसेदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसङ्क्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम मगस्त्यो भगवास्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं
भास्करं भुवनेश्वरं सर्वदेवात्मको हेस तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अस्मिनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डको सुमान् हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुःषामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः सूर्याय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय शारङ्गाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्ते स वैभूतं तमेव सृजति प्रभुः पायत्ते स तपत्ते स वर्षत्ते स गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसेदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसङ्क्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्रीवाल्मीकीये रामायणे युद्धकाण्डे अगस्त्यप्रोक्तम् आदित्यहृदयस्तोत्रं सम्पूर्णम् व्यासप्रोक्तं सूर्यहृदयस्तोत्रम् व्यास उवाच
अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैरिग्यजुसामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्धनातेनैव मन्त्रतः ॐ खन्द्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जात यज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यमुमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां पराङ्गतिं विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय दुजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विह्निं विधिवज्जुहुयाज्जातवेदसम् ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः व्यासप्रोक्तं सूर्यहृदयस्तोत्रं सम्पूर्णम् याज्ञवल्क्यकृतं सूर्यस्तोत्रं याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः नमोऽग्निसोमभूताय जगतः कारणात्मने भास्कराय परं तेजस्सौषुम्नरुचिबिभ्रते कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे ध्येयाय विष्णुरूपाय परमाक्षररूपिणे बिभर्ति यस्सुरगणा नाप्यायेन्दुं स्वरश्मिभिः स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः तस्मै त्रिकालरूपाय नमः सूर्याय वेधसे अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणं
यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते। स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते। पवित्रकारणात्माय तस्मै शुद्धात्मने नमः। नमः सवित्रे सूर्याय भास्कराय विवस्वते। आदित्यायादिभूताय देवादीनां नमो नमः। हिरण्मयं रथं यस्य केतवो मृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। विष्णुपुराणे तृतीयभागे पञ्चमाध्यायनितर्गतं याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्। श्रीवाल्मीकीये रामायणे युद्धकाण्डे अगस्त्यप्रोक्तम् आदित्यहृदयस्तोत्रं सम्पूर्णम्। व्यासप्रोक्तं सूर्यहृदयस्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैरिग्यजुषामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्धना तेनैव मन्त्रतः। ॐ खन्द्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतं भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः। पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत्। नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अम्बिकापतये तुभ्यमुमायाः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां पराङ्गतिं विश्वं पशुपतिं भीमं नरनारीशरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमम् प्रातःकालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय दुजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितम्। सर्वपापप्रशमनं वेदसारसमुद्भवम् ब्राह्मणानां हितं पुण्यं ऋषिसङ्घैर्निसेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विह्निं विधिवज्जुहुयाज्जातवेदसम्। ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। व्यासप्रोक्तं सूर्यहृदयस्तोत्रं सम्पूर्णम्।
याज्ञवल्क्यकृतं सूर्यस्तोत्रम्। याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः। नमोऽग्निसोमभूताय जगतः कारणात्मने भास्कराय परं तेजस्सौषुम्नरुचिबिभ्रते कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे ध्येयाय विष्णुरूपाय परमाक्षररूपिणे बिभर्ति यस्सुरगणा नाप्यायेन्दुं स्वरश्मिभिः स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः। हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः तस्मै त्रिकालरूपाय नमः सूर्याय वेधसे। अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते। सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणम् यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते। स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते पवित्रकारणात्माय तस्मै शुद्धात्मने नमः। नमः सवित्रे सूर्याय भास्कराय विवस्वते आदित्यायादिभूताय देवादीनां नमो नमः। हिरण्मयं रथं यस्य केतवो मृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। विष्णुपुराणे तृतीयभागे पञ्चमाध्यायनितर्गतं याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्।